अथ षडङ्कन्यासः। ॐ मनोजूतृजुपतामादस्य बृहस्पतिर्जज्ञमिमं तनोद्वरिष्ठं जज्ञगुं समिमन्ददातु विश्वे देवास इह मादयन्तामों प्रतिष्ठा। ॐ हृदयाय नमः। ॐ अभोजनिः समिधाजनानां प्रतिधेनुमिवायति मुखासम्मा जपा इव प्रवया मुजिहानाः प्रवानवः शिश्रतेनाकमच्च। ॐ शिरसि स्वाहा। ॐ मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृताजातमग्निं मा कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः। ॐ शिखाय वसट्। ॐ मर्माणि ते वर्मणा छादयामि सोमस्त्वा राजामृतेनानुवस्तां मा पुरोर्वरीयो वरुणसे कृणोतु जयन्तं त्वानुदेवा मदन्तु। ॐ कवचाय हुम्। ॐ विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पाता सम्बाह्व्यान्धमति सम्पतत्रैर्ध्या वा भूमि जनयन् देव एकाः। ॐ नेत्रत्राय वोषट्। ॐ मानस्तो।